श्रीमत्पयोनिधिनिकेतनचक्रपाणे भोगीन्द्रभोगमणिराजितपुण्यमूर्ते योगीश शाश्वत शरण्यभवाब्धिबोध लक्ष्मी नृसिंह मम देहि करावलम्बम् ब्रह्मेन्द्ररुद्रमरुदर्ककिरीटकोटि सङ्घट्टिताङ्घ्रिकमलामलकान्तिकान्त लक्ष्मीलसत्कुच सरोरुहराजहंस लक्ष्मी नृसिंह मम देहि करावलम्बम् संसारदावदहनाकरभीकरोरु ज्वालावल्धीभिरधिगग्धतनूरुहस्य त्वत्पादपद्मसरसीरुहमागतस्य लक्ष्मी नृसिंह मम देहि करावलम्बम् संसारजालपतितस्य जगन्निवास सर्वेन्द्रियार्थपटिशाग्रजशोभमस्य प्रोत्कम्बितप्रचुरतालुकमस्तकस्य लक्ष्मी नृसिंह मम देहि करावलम्बम् संसारकूपमधिघोरमगाधमूलम् सम्प्राप्य दुःखशतसर्पसमाकुलस्य दीनस्य देव कृपया पदमागतस्य लक्ष्मी नृसिंह मम देहि करावलम्बम् संसारभीकरकरीन्द्रकराभिघात निष्पीड्यमानवपुषः सकलात्रिनाश प्राणप्रयाणभवभीतिसमाकुलस्य लक्ष्मी नृसिंह मम देहि करावलम्बम् संसारसर्पविषदिग्धमहोघ्रतीव्र दंष्ट्राग्रकोटिपरिदष्टविनिष्टमूर्ते नागारिवाहनसुधाब्धिनिवासशौरे लक्ष्मी नृसिंह मम देहि करावलम्बम् संसारवृक्षबीजमनन्तकर्म शाखायुधं करणपत्रमनङ्घपुष्पम् आरुह्य दुःखफलितस्सगितत्तयाल्दो लक्ष्मी नृसिंह मम देहि करावलम्बम् संसारसागरविशालकरार्धकाल्ध नग्रग्रहग्रसितनिग्रहविग्रहस्य व्यग्रस्य नाहनिचतोर्मिनिपीडितस्य लक्ष्मी नृसिंह मम देहि करावलम्बम् संसारसागरनिमज्जनमुह्यमानम् दीनं विलोकय विभो करुणाधिदे माम् प्रह्लादखेदपरिहारपरावतार लक्ष्मी नृसिंह मम देहि करावलम्बम् संसारघोरगहने च रतो मुरारे मारोग्रभीकरमृगप्रचुरार्थितस्य आर्तस्य मत्सरनिधाकसुदुःखितस्य लक्ष्मी नृसिंह मम देहि करावलम्बम् भद्वा कलेयमपटा बहुदर्जयन्त कर्ष्यन्ति यत्र भवपाशशतैर्युतं माम् एकाकिनं परवशं सकितं दयाल्दो लक्ष्मी नृसिंह मम देहि करावलम्बम् लक्ष्मीपते कमलनाभ सुरेश विष्णो यज्ञेश यज्ञमधुसूदन विश्वरूप ब्रह्मण्य केशव जनार्दन वासुदेव लक्ष्मी नृसिंह मम देहि करावलम्बम् एकेन चक्रमपरेण करेण शङ्ख मन्येन सिन्धुतनयामवलभ्यतिष्ठन् वामे नरेण वरदाभयपद्मचिह्नम् लक्ष्मी नृसिंह मम देहि करावलम्बम् अन्तस्य मे हृदविवेकमहाधनस्य चोरैर्महाबलिभिरीन्द्रियनामधेयैः मोहान्धकारकुहरे विनिपादितस्य लक्ष्मी नृसिंह मम देहि करावलम्बम् प्रह्लादनारदपराशरपुण्डरीक व्यासादिभागवत पुङ्गवहृन्निवास भक्तानुरक्तपरिपालनपारिजात लक्ष्मी नृसिंह मम देहि करावलम्बम् लक्ष्मी नृसिंह चरणाब्जमधुव्रतेन स्तोत्रं कृतं शुभकरं भुवि शङ्करेण ये तत्पठन्ति मनुजा हरिभक्तियुक्ता ते యాంతి తత్పద సరోజమఖండ రూపం. మీరు ఎన్నో ప్రయత్నములు చేసి కూడా మీరు అనుకున్న కార్యము జరగడము లేదు అంటే మనకు దైవానుగ్రహం లేదని అర్థం. అలాంటి దైవానుగ్రహాన్ని ప్రసాదించే నరసింహస్వామి స్తోత్రం ఇది. ఒక్కసారి భక్తి శ్రద్ధలతో వింటే అసాధ్యాన్ని కూడా సాధ్యం చేసే నరసింహస్వామి స్తోత్రం. అలాంటి ఒక అద్భుతమైన స్తోత్రం మీరొక్కరే వింటే సరిపోతుందా? మీకు తెలిసిన అందరికీ షేర్ చేయండి. ఈ వీడియోని లైక్ చేయండి. మళ్ళీ ఇంకొక వీడియోలో కలుద్దాం. జై జై శంకర, హర హర శంకర.